गातुं यज्ञाय गातुं यज्ञपतये देवेः स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः पूर्वं जिगातु वेत्सयं सं नो हस्तु द्विपदेः सं चतुष्पदे ॐ शान्ति शान्ति शान्तिः सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात् स भूमिं विश्वतो भृत्वा आत्यरिष्टदशाङ्गुलं पुरुषः वेदं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येषानः यदनेन तिरोहति एतावानस्य महिमा अतो याजवंश पुरुषः पारोस्य विश्वभूतानि त्रिपादस्यामृतान् देवे त्रिपादोदय पुरुषः पारोस्येह भवात् पुनः ततो विश्वज्ञाक्रामतो शासनानसने हवे तस्मात् विराजयत विराजो अरिपुरुषः स यतो अत्यरिच्यत पश्चात् भूमिमरो पुरः यत्पुरुषेण हविषाः देवा यज्ञमतं बत वसन्तो अस्य सीदायं ग्रीष्म इमा शरत्तरिः सप्तस्य सम्परिरयः त्रिसप्तसमिराकृताः देवाय यज्ञं तं बालाः अवग्नं पुरुषं पशुं तं यज्ञं बर्हिषि कृक्षन्नो पुरुषं जातमकृतः तेन देवा हययन्त स्वाद्य ऋषयशये तस्मात् यज्ञात् सर्वभूतः संवृतं पृषदायं पशुवुस्तावुश्चक्रे वायुव्यानो आराज्यां ग्राम्याश्च ये तस्मात् यज्ञात् सर्वभूतः अरुचसामानि जज्ञिरे चान्दावंसि जज्ञिरे तस्मात् यगुस्तस्मात्तयायत तस्मात् स्वाहयायन्त ये केचो हुवयादकः गावो हयज्ञिरे तस्मात् जाताः यावयः यत्पुरुषं व्यदरुः कतिराव्यकल्पयन् मुखं किमस्य कौ बाहो गावो रूपाहुचेते ब्राह्मणोः मुखमासीत् बाहुराजन्यकृतः ओरुतरस्य यर्वयस्यः पाद्यावुं शूद्रो हयायत चन्द्रमा मनसो जातः चक्षु सूर्यो हयायत मुखादिन्द्राग्निश्च प्राणात् वायुरयायत नाभ्यः शीतन्तरिक्षं शेषणोद्यो समवर्तत पाद्यावुं भूमिर्दिशश्रोत्रात् ततः लोकागुमकल्पयन् वेरहमेतं पुरुषं महन्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य वीरः नामानि कृत्वा हविवदं जरास्ते दता पुरस्तार्यमुदायहारः शक्रप्रविद्वान् त्ररिशश्चतस्रः तमेवं बीर्वान् अमृतह्यभवति नाज्यपन्दाहयनाय विद्यते यज्ञेन यज्ञमययन्त देवाः तमिधर्माणि प्रथमाञ्जसन् ते खनकं महिमाना चचन्ते यत्र पूर्वे सार्यसन्ति देवाः आर्यसमुद्रप्रविव्ययसा च विश्वकर्मणा समर्वतरादि
tasya swasta viradadrupameti tatpurusasya vishvamadhyanamadrehe verahametam purusam mahantam adityavarnam tamasa parastat tamevam bilvan amruta hiyavavati nanjapanda pidhyate ajanaya prajapatisarati garbhehantaha ajayamano bahuda vijayate tasya nida pariyananti yonim manichinam padamiksanti verataha yo devebhyaha tapati yo devanaham purohitaha purvo yo devebhyo jataha namo ruchaya brahmaye arucha brahma janayantaha deva agretada bruvanna jasvaivam brahmano vidyate tasya deva hasambasehe krechate lakshmi sapanyoho ahoratre pasve naksantrani rupam advinovyatam istam manisana amum manisana sarvam manisana om tatsam yora brunimahe gatum yajnaya gatum yajnapataye devihi svastirattu naha svastirmanusevyaha urdam jigatu vesayam samno hastu dipadehe